सच को जानना हो। मिजोरम विधानसभा निर्वाचनाय छत्तीसगढ़ विधानसभा निर्वाचनस्य प्रथमचरणाय च नामांकन प्रत्यावर्तनस्य अद्य अन्तिमः दिवसः। मध्यप्रदेश विधानसभा निर्वाचनाय अथ च छत्तीसगढ़ विधानसभा निर्वाचनस्य द्वितीयचरणाय हि नामांकन प्रक्रिया प्रवर्तमाना। कांग्रेस दलेन राजस्थाने 43 प्रत्याशीनां द्वितीया सूची, छत्तीसगढ़े 7 प्रत्याशीनाम् अन्तिमा सूची च प्रकाशिता। आम आदमी पार्टी इत्येतेन दलेन छत्तीसगढ़े 12 प्रत्याशीनां चतुर्थी सूची अपि प्रकाशिता। अद्य नवदिल्ल्याम् आयोज्यमानं सहकारी निर्यात विषये राष्ट्रीय संगोष्ठीमालक्ष्य स्यात् केन्द्रीय गृह सहकारिता मन्त्रिणः अमित शाहस्य सम्बोधनम्। एकदिवसीये एतस्मिन् आयोजन विशेषे सहस्राधिक प्रतिभागिनः गृह्णन्ति भागम्। इस्राएल देशस्य प्रधानमन्त्री बेंजामिन नेतन्याहू इत्यसौ अनेकैः पाश्चात्यदेशीयैः नेतृभिः सह संवादं साधितवान्। हमास इत्यातङ्कि संघटनविरुद्धस्य जायमानस्य संघर्षस्य विषये असौ सर्वान् सूचितवान्। तावत् फ्रांस देशस्य राष्ट्रपतिः इमैनुएल मैक्रोन् इत्येषः तत्र इस्राएल देशमद्य प्राप्नुयात्। ऑपरेशन अजेय इत्यस्य अभियानस्य अन्तर्गतं षष्ठं विमानम् इस्राएल देशात् नेपालस्य नागरिकद्वयेन सह 43 जनान् भारतं प्रापितवत्। केन्द्रीय ग्रामीण विकास राज्यमन्त्री फग्गन सिंह कुलस्ते इत्यसौ इस्राएल देशतः आगतान् सर्वान् अभिनन्दितवान्। क्रीडावार्तासु अन्ताराष्ट्रीय क्रिकेट परिषदः विश्वचषक प्रतियोगितायां भारतस्य विजयक्रमः निरन्तरं जायमानः। न्यूजीलैंड दलं चतुस्तोभरक्षापुरस्सरं भारतीयदलं पराजितवत् अथ अंकतालिकायां शीर्षस्थानं प्राप्तवत्। कोहली 95 धावनाङ्कान् अर्जितवान्। अद्य पाकिस्तानदलं तावत् अफगानिस्तानदलसम्मुखम्। अथ अद्य चीनदेशे प्रचलति एशियन पैरागम गेम्स इत्यत्र भारतीय क्रीडकाः स्वयोग्यतां प्रदर्शयितुं सिद्धाः। एथलेटिक्स, शूटिंग, टेबल टेनिस, साइक्लिंग इत्येतासां खेलानां च आयोजनम् अत्र समुपकल्पितम् अस्ति। अभिवादये, अहमस्मि नारायण दत्त मिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। मिजोरमे एकचरणीय विधानसभा निर्वाचनाय नामांकन प्रत्यावर्तनस्य अद्य अन्तिमतिथिः अस्ति। सममेव छत्तीसगढ़े प्रथमचरणाय नामांकन प्रत्यावर्तनस्य अद्यैव अन्तिमः दिवसः अस्ति। तावत् नामांकनपत्राणाम् अन्वीक्षणं जातमस्ति। मिजोरमे 40 विधानसभासन्देषु, छत्तीसगढ़े 90 विधानसभासन्दवर्तिषु 20 आसन्देषु नवंबर मासस्य 7 दिनाङ्के मतदानम् अनुष्ठितं भवेत्। मध्यप्रदेशे 30,200 विधानसभाक्षेत्राणां, छत्तीसगढ़स्य 70 विधानसभाक्षेत्राणां च कृते मतदानं नवंबर मासस्य 17 दिनाङ्के भवेत्। छत्तीसगढ़ विधानसभा निर्वाचनानि आलक्ष्य कांग्रेस दलेन स्वीया तृतीया सूची रविवासरे प्रख्यापिता। अस्यां सूच्यां 7 नाम्नां घोषणा कृता अस्ति। इतः पूर्वं द्वितीयसूच्यां कांग्रेस दलेन 53 नाम्नां घोषणा कृता आसीत्। आहत्य कांग्रेस दलं छत्तीसगढ़े सर्वेषां स्वकीय 90 प्रत्याशीनां सूचीं ख्यापितवत्। आगामी राजस्थान विधानसभा निर्वाचनार्थं कांग्रेस दलेन प्रत्याशिनां द्वितीया सूची अपि प्रकाशिता। कांग्रेस दलस्य अस्यां सूच्याम् आहत्य 43 आसन्दानां कृते नामोद्घोषणा जाता अस्ति। कांग्रेस दलेन पूर्वं शनिवासरे प्रथमसूची प्रकाशिता आसीत्, यस्मिन् 33 प्रत्याशीनां नामोद्घोषणा जाता। ध्येयास्पदमस्ति यत् राजस्थाने विधानसभायाम् आहत्य 200 आसन्दाः सन्ति। सर्वेषु आसन्देषु
एकस्मिन् दिने एव मतदानं भवेत्। नवम्बर् मासस्य 25 दिनाङ्के च प्रदेशे मतदानम् अनुष्ठितं स्यात्। डिसेम्बर् मासस्य 3 दिनाङ्के परिणामोद्घोषणा जायेत इति। भाजपा इत्येतस्य दलस्य राष्ट्रीय अध्यक्षः जेपी नड्डा तमिलनाडुराज्यस्य यात्रायै 4 सदस्यानां प्रतिनिधिमण्डलं निर्मितवान्, यत्र भाजपा कार्यकर्तारः राज्यप्रशासनस्य दुर्व्यवहारं सहन्ते। एतस्मिन् 4 सदस्यीय प्रतिनिधिमण्डले पूर्वमुख्यमन्त्री, पूर्वकेन्द्रीयमन्त्री, सांसदः च डीवी सदानन्दगौडाः, मुम्बईनगरस्य पूर्वारक्षायुक्तः सांसदः च डॉक्टर सत्यपाल सिंहः, आन्ध्रप्रदेशस्य दलगतप्रदेशाध्यक्षा डी पुरन्देश्वरी, सांसदः पीसी मोहनः इत्येते सम्मिलिताः सन्ति। केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः अद्य नवदिल्ल्यां सहकारी निर्यात विषये राष्ट्रीय संगोष्ठीं सम्बोधयेत्। राष्ट्रीय सहकारी निर्यात समवायेन अस्य आयोजनं क्रियते। अमित शाहः NCEL इत्यस्य चिह्नस्य अन्तर्जालफलकस्य विवरणपत्रकस्य च लोकार्पणं कुर्यात्। सममेव NCEL इत्यस्य सदस्येभ्यः सदस्यताप्रमाणपत्राणि अपि असौ अद्य वितरेत्। इयं संगोष्ठी सहकारी क्षेत्रं दृढं कर्तुं समायोज्यते। एतस्यां राष्ट्रीय संगोष्ठ्यां सहस्राधिकाः प्रतिभागिनः भवेयुः। संगोष्ठ्यां सहकारिता सम्बद्धाः हितधारकाः अपि बृहत् संख्यायाम् अन्तर्जालमाध्यमेन सम्मिलिताः भवेयुः। अधुना अल्पविरामस्य कालः। अल्पविरामानन्तरं झटिति सम्मिलामः। तुम्हें पता है इन्वेस्टर्स के लिए एक इन्वेस्टर प्रोटेक्शन फंड होता है IPF, लेकिन अगर तुम्हारा ट्रेड एक्सचेंज पर एग्जीक्यूट नहीं हुआ या फिर कोई गारंटीड रिटर्न्स वाली स्कीम है तो ये IPF आपकी मदद नहीं कर सकता है। और अगर आपका ब्रोकर ही डिफॉल्टर बन जाए तो फिर IPF आपको कॉम्पेंसेशन दिला सकता है। कहाँ से सीखा? NSE की साइट पर। सोच कर समझ कर इन्वेस्ट कर। पुनरपि स्वागतं समेषां वार्ताप्रियाणाम्। इस्रायेल् हमास् इत्येतयोः संघर्षः अनवरतं वर्धमानः अस्ति। तत्रैव इस्रायेल् देशस्य प्रधानमन्त्री बेञ्जामिन् नेतन्याहू इत्यसौ पश्चिमदेशानां नेतृभिः सह दूरभाषया संवादम् आचरितवान्। फ्रान्स्, स्पेन्, नीदरलैण्ड् देशानां नेतृभिः सह संवादे तेन हमास् इत्येतेन सह संघर्षविषये सूचनाः ख्यापिताः। नेतन्याहू इत्यसौ हमास् इत्यस्य सैन्यशासनक्षमतां समापयितुं जनानाम् एकतायाः दृढसङ्कल्पविषये उक्तवान्। तत्रैव फ्रान्स् देशस्य राष्ट्रपतिः इमैनुअल् मैक्रोन् अद्य इस्रायेल् देशं गन्तुं शक्नोति। सममेव नीदरलैण्ड् देशस्य प्रधानमन्त्रिणः मार्क रूटे इत्येतस्य मङ्गलवासरे इस्रायेल् गमनस्य अपि सम्भावना अस्ति। ऑपरेशन अजेय इत्यस्य अभियानस्य अन्तर्गतं 6ठं विमानम् इस्रायेल् देशात् भारतीयनागरिकैः सह भारतं प्रत्यागतम्। 6ठे एतस्मिन् विमाने आहत्य 43,100 यात्रिकाः आसन्। एतस्मात् विमानात् नेपालदेशस्य नागरिकद्वयमपि भारतं प्रापितम्। केन्द्रीय ग्रामीण विकास राज्यमन्त्री फग्गन सिंह कुलस्ते इत्यसौ इस्रायेल् देशतः आगतान् सर्वान् नेतान् अभिनन्दितवान्। विदेशमन्त्री डॉक्टर एस जयशंकरः कैनडा देशे भारतीय राजनयिकानां सुरक्षाम् आलक्ष्य चिन्तां प्रकटितवान्। विदेशमन्त्री उक्तवान् यत् सुरक्षां निध्याय तत्र कैनडा देशे भारतपक्षतः वीजा इत्याख्या सेवा स्थगिता अस्ति। Ensuring safety and security of diplomats is the most fundamental aspect of the Vienna Convention. And right now, that is what has in many ways been challenged in Canada, that our people are not safe, our diplomats are not safe. If we see progress there, I would like very much to resume the issue of visas. जम्मू कश्मीरस्य रामबन जनपदे मेरी माटी मेरा देश इत्यस्य अभियानस्य अन्तर्गतं मिट्टी को नमस्कार और वीर को नमस्कार अर्थात् मृत्तिकायै नमस्कारः वीरेभ्यः च नमस्कारः इत्याख्यः कार्यक्रमविशेषः सम्पन्नताम् अवाप्नोत्।
अत्र जनपदस्य सर्वेषु 11 प्रखण्डेषु 33 नगरपालिकासु च अमृतकलशयात्रां सम्पाद्य ततः आनीतं मृत्तिकातण्डुलादिकं जनपदस्य मुख्यालये एव स्थापितं जातं। रामबन इत्यस्मात् जनपदात् एते अमृतकलशाः जम्मूनगरं निश्यन्ते, यतः अक्टोबर् मासस्य 31 दिनाङ्के राष्ट्रिय एकता दिवसस्य अन्तिमसमारोहाय नवदिल्ल्याः कर्तव्यपथे अमृतवाटिकां प्रति एतेषां प्रापणस्य कार्यक्रमः निर्धारितः अस्ति। ह्यः तावत् तत्र कार्यक्रमस्थले विशेषकार्यक्रमः अपि अनुष्ठितं गतः। क्रीडावार्तासु अन्ताराष्ट्रिय क्रिकेट् परिषदः एकदिवसीय विश्वचषक प्रतियोगितायाः एकविंशे संघट्टे ह्यः भारतस्य सामुख्यं कुर्वत् न्यूजीलैण्ड् दलं पराजितम् अभवत्। हिमाचलप्रदेशस्य धर्मशाला क्रीडाङ्गणे एष संघट्टः क्रीडितः जातः। इतः पूर्वं दलद्वयमेव स्वचतुर्षु संघट्टेषु विजयं प्राप्य अङ्कतालिकायां प्रथमे द्वितीये च स्थानयोः राजमानम् आसीत्। तावत् स्पर्धापुरुषः मोहम्मद शमी इत्यसौ चितः जातः, यतः तेन पूर्वं न्यूजीलैण्ड् दलस्य 5 क्रीडकाः बहिष्कृताः आसन्। यद्यपि डेरिल् मिचेल् इत्येतेन 30 धावनाङ्काः अर्जिताः आसन्, परम् अन्ततः लक्ष्यमनुसरता भारतीयदलेन 20 वर्षाणामनन्तरं विश्वचषक प्रतियोगिते इतिहासे न्यूजीलैण्ड् दलविरुद्धं जयः उपार्जितः एव। प्रधानमन्त्री नरेन्द्र मोदी अपि भारतीयदलेन समुपार्जितं विजयं वीक्ष्य तत्र एक्स् इत्याख्ये सामाजिकान्तर्जालपटले भारतीयं क्रिकेट् दलं वर्धापितमस्ति। तेन तत्र लिखितं, न्यूजीलैण्ड् दलविरुद्धम् आप्ताय एतस्मै विशिष्टजयाय भारतीय क्रिकेट् दलाय वर्धापनं नूनम् एष अद्भुतदलप्रयासः आसीत्, यत्र सर्वेषां योगः आसीत्। क्रीडाङ्गणे भवतां समर्पणं कौशलं च अनुकरणीयतां धत्ते इति। अद्य चेन्नईनगरस्य एम्.ए. चिदम्बरं क्रीडाङ्गणे अन्ताराष्ट्रिय क्रिकेट् परिषदः एकदिवसीय विश्वचषक प्रतियोगितायां पाकिस्तानदलम् अफगानिस्तानदलस्य साम्मुख्यं कुर्यात्। उपान्त्यचक्रं यावत् स्वदलस्य आशां दृढां कर्तुं दलद्वयार्थमेव अद्यतनी स्पर्धा जयम् आलक्ष्य अतीव महत्त्वपूर्णा अस्ति। शारदीयनवरात्रस्य अद्य नवमः अन्तिमः च दिवसः अस्ति। महानवम्याः अवसरे अद्य मातुः दुर्गायाः सिद्धिदात्री-स्वरूपस्य पूजनं जायमानमस्ति। नवमीम् उपलक्ष्य देशस्य अखिलेषु मातृमन्दिरेषु पूजार्चनादिकम् आप्रातः जनैः सश्रद्धं क्रियमाणमस्ति। राजधान्याः छतरपुरमन्दिरे अपि भक्तानां सम्मर्दः दरीदृश्यमानः। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।